ॐ ओंकारोबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं तृतीय स्कंध षड्विंशोऽध्यायः। महदादि भिन्न भिन्न तत्वमानकर उत्पत्ति वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखात् अमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यत् विदित्वा विमुच्येत पुरुषः प्रकृतैर्गुणैः। ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णयेतत्ते त्वदयग्रन्थिभेदनम्। अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिर्विश्वं येन समन्वितम्। स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छैवोपगताम् अभ्यपद्यतलीलया। गुणैर्विचित्रः सृजतिं स्वरूपः प्रकृतिं प्रजा विलोक्य मुमुहे सद्यः स इह ज्ञानगुहया। एवं पराभिचारेण कर्तृत्वं प्रकृते पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते। तदस्य संस्कृतिर्बन्धः पारतन्त्र्य च तत्कृतं भवत्य कर्तृशस्य साक्षिणो निवृत्तात्मनः।
कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्। देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसच्च ददात्मकम्। श्रीभगवानुवाच यत्त्रिगुणम् अव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुर्विशेषं विशेषवत्। पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः। महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नव तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे। इन्द्रियाणि दशश्रोत्रं त्वग्दृग्रसननासिका वाक्करौ चरणौ मेढ्रं पायुर्दशमुच्यते। मनोबुद्धिरहङ्कार चित्तं इत्यन्तरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया। एतावानेव संख्यातो ब्रह्मण सगुणस्य सन्निवेशो मया प्रोक्तो यः काल पञ्चविंशकः। प्रभावं पौरुषं प्राहुः कालमेके जतो भयम् अहङ्कार विमूढस्य कर्तृः प्रकृतिमीयुषः। प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा जतः स भगवान् काल इत्युपलक्षितः। अन्तः पुरुषरूपेण कालरूपेण जो बहिः समन्वेत्ते सत्त्वानां भगवान् आत्ममायया। दैवात्खिभूतधर्मिण्यां स्वस्यां योनौ परः पुमान् आधत्त वीर्यं सासूत महत्तत्त्वं हिरण्मयम्। विश्वम् आत्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसापि भक्तिभ्रम् आत्मप्रस्वापनं तमः। यत्तत्सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकम्। स्वच्छत्वं विकारित्वं शान्तत्वम् इति चेतस वृत्तिर्भिलक्षणं प्रोक्तं यथापां प्रकृतिः पराः। महत्तत्त्वादिविकुर्वाणा भगवद्वीर्यसम्भवात् क्रियाशक्तिरहङ्कार त्रिविध समपद्यत। वैकारिकस्तदेशश्च तामसश्च जतो भव मनसश्चेन्द्रियाणां च भूतानां महतामपि। सहस्रशिरसं साक्षात् जमनन्तं प्रचक्षते संकर्षणाख्यं पुरुषं भूतेन्द्रियो मनोमयम्। कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं सन्तघोरविमूढत्वम् इति वा स्यादहं कृते। वैकारिकाद्विकुर्वाणान् मनस्तत्त्वम् अजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः। यद्विदुर्ह्य निरुद्ध्याख्यं ऋषिकाणामधीश्वरं शारदेदि वरश्यामं संग्राह्यं योगभीषणैः। तैजसात्तु विकुर्बाणात् बुद्धितत्त्वम् अद्भुत्सति द्रव्यस्फुरणं विज्ञानम् इन्द्रियाणामनुग्रह। संशयोऽथ विपर्यासो निश्चयः श्रुतिरेव च स्वाप इत्युच्यते बुद्धेर्लक्षणं वृत्तितः पृथक्। तेजयेषानिन्द्रियाण्येव क्रियाज्ञानो विभागश प्राणस्य हि क्रियाशक्तिर्बुद्धे विज्ञानशक्तिता। तामसाच्च विकुर्वाणा भगवद्वीर्यचोदितात् शब्दमात्रम् अभूत्तस्मान् नवः श्रोत्रं तु शब्दगम्। अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वम् एव च
तन्मात्रत्वं च न वशो लक्षणं कवयो विदुः भूतानां छिद्रदातृत्वं बहिरन्तरमवेव च प्राणेन्द्रियात्मधिष्णुत्वं नभसो वृत्तिलक्षणम् नभस शब्दतन्मात्रात् कालगत्या विकुर्वत स्पर्शो भवत्ततोपाह्युस्तक्स्पर्श च संग्रह मृदुत्वं कठिनत्वं च सत्यं उष्णं त्वमेव च एतत्स्पर्शस्य संस्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहन् प्राप्तिर्नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणामात्मत्वं वायोः कर्माभिलक्षणम् वायोश्च स्पर्शतन्मात्रात् रूपं दैवेरिताभूत् समुत्थितं तदस्तेज चक्षुरूपोपलम्बनम् द्रव्याकृतित्वं गुणतः व्यक्तिसंस्थात्वमेव च तेजस्वं तेजस साध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पानम् अदनं हिममर्दनं तेजसो वृत्तयस्त्वेतः शोषणं क्षित्रुडेव च रूपमात्राद्विकुर्बाणा तेजसो दैवचोदितात् रसमात्रं भूतस्मादम् अम्भोजिह्वारसग्रह कषायो मधुरसिक्तः कट्टम्ल इति नैकधा भौतिकानां विकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणो नाप्यायनोन्दनं तापापनोद भूय स्तवम्बंभसो वृत्तयस्त्विमः रसमात्राद् विकुर्बाणा दम्भसो दैवचोदितात् गन्धमात्रम् अभूतस्मात् पृथ्वीघ्राणस्तु गन्धकः करम्भ पूतिसौरभ्य सन्तोग्लामा दिवि पृथक् द्रव्यावयववैषम्यात् गन्ध एको विभिद्यते भावनं ब्रह्मणः स्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोभेद पृथिवीवृत्तिलक्षणम् नभो गुणविशेषोऽर्थो यस्य तत्स्रोतमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमिर्गुणविशेषोऽर्थो यस्य स घ्राण उच्यते परस्य दृश्यते धर्मो ह्यपरस्मिन् समन्वयात् अतो विशेषभावानां भूमावेवोपलक्ष्यते एतान् संहत्य यदा महादादीन् सप्तवै कालकर्म गुणपेतो जगदादिरुपाभिशत् ततस्तेनोनुविद्धेभ्यो युक्तेभ्यो नमचेतनम् उत्थितं पुरुषो यस्मात् उदतिष्ठ दशौ विराट् एतदण्डं विशेषाख्यां क्रमवृद्धै दशोत्तरे तोयादिभिः परिवृतं प्रधानो नावृतैर्बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयादण्डकोशाद्दूताय सलिले स्यात् तमाविश्य महादेवो बहुधा निर्विभेदकम् निरभिद्य तस्य प्रथमं मुखं वाणी ततोऽभवत् वाण्यावह्निरथो नाशे प्राणतो घ्राण एतयोः घ्राणात् वायुरभिभिद्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिद्येतां कर्णौ श्रोत्रं ततो दिशः निर्विभेद विराजस्त्वम् उग्रस्म श्राद्धयस्ततः तत औषधयश्चास्मन् शिश्नं निर्विभिदे ततः रेतस्तस्मात् आप आसन्नर् अभिभिद्यते वै गुदम् गुदात् अपानोपानाच्च मृत्युर्लोको भयङ्करः हस्तौ च निरभिद्येतां बलं ताभ्यां ततः स्वराट् पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः
नाट्यस्य निरभिद्यन्त ताभ्यो लोहितमाभृतं नद्यस्ततः समभवन् उदरं निरभिद्यतः क्षुत्पिपासे ततः स्यातां समुद्रे श्वेतवयोरुभूत् अथस्य हृदयं भिन्नं हृदयानमन उत्थितं मनस चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पति अहंकार ततो रुद्र चित्तं चैतस्ततोऽभवत् एते ह्यभ्युत्थितात्येव नैवास्योत्थापने सकन् पुनराविविशुःखानि तमुत्थापयितुं क्रमात् बह्निर्वाचा मुखं भेजे नोदतिष्ठत्तदा विराट् घ्राणेन नासिके वायुर्नोदतिष्ठत्तदा विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्तदा विराट् त्वचं रोमभिरोषध्ये नोदतिष्ठत्तदा विराट् रेतसा शिश्नमापस्तु नोदतिष्ठत्तदा विराट् गूढं मृत्युरपानेन नोदतिष्ठत्तदा विराट् हस्ताविन्द्रो बलेनैव नोदतिष्ठत्तदा विराट् विष्णुर्गतैव चरणौ नोदतिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् क्षित्रिभ्यामुदरं सिन्धुर्नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत्तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञ प्राविशज्जदा विराट् तदैव पुरुष सलिलादूतदस्थितः यथा प्रसक्तं पुरुषं प्राणेन्द्रियमनोधिय प्रभवन्ति विनाजेन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगः प्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विदित्यात्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयः स्कन्धे कापिलेये तत्त्वसमाम्नाये षड्विंशोऽध्यायः भीमस्यापि रणे भङ्गो मुने अपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।